श्रीरामदुर्ग स्तोत्रम्। ॐ अस्य श्री रामदुर्ग स्तोत्र मंत्रस्य विश्वामित्र ऋषिः अनुष्टुप् छन्दः। श्रीरामो देवता रामबीजं नमः शक्तिः रामाय कीलकं श्री सीताराम प्रीत्यर्थे पाठे विनियोगः। ॐ श्रीरामो रक्षेन मां प्राच्यां रक्षेदयां यातु लक्ष्मणः। प्रीतिच्यां भरतो रक्षेत् उदिच्यां शत्रुमर्दनः। ऐशान्यां जानकी रक्षेत् आग्नेयां रविनन्दनः। विभीषणस्तु नैऋत्यां वायव्यां वायुनन्दनः। ऊर्ध्वं रक्षेन् महाविष्णुर्मध्यं पातु नृकेसरी। अधस्तु वामनः पातु सर्वतः पातु केशवः। सर्वदा कपीसेनाद्याः सर्वमर्कटनायकाः। चतुर्द्वारं सदा रक्षेत् चतुर्भिः कपिपुङ्गवैः। श्रीरामाख्यं महादुर्गं विश्वामित्रकृतं शुभम्। यः स्मरेद् भयकाले तु सर्वशत्रुविनाशनम्। रामदुर्गं पठेद् भक्त्या सर्वोपद्रवनाशनम्। सर्वसम्पत्प्रदं नृणां स गच्छेद् वैष्णवं पदम्। ॐ श्रीरामो रक्षेन मां प्राच्यां रक्षेदयां यातु लक्ष्मणः। प्रीतिच्यां भरतो रक्षेत् उदिच्यां शत्रुमर्दनः। ऐशान्यां जानकी रक्षेत् आग्नेयां रविनन्दनः। विभीषणस्तु नैऋत्यां वायव्यां वायुनन्दनः। ऊर्ध्वं रक्षेन् महाविष्णुर्मध्यं पातु नृकेसरी। अधस्तु वामनः पातु सर्वतः पातु केशवः। सर्वदा कपीसेनाद्याः सर्वमर्कटनायकाः। चतुर्द्वारं सदा रक्षेत् चतुर्भिः कपिपुङ्गवैः। श्रीरामाख्यं महादुर्गं विश्वामित्रकृतं शुभम्। यः स्मरेद् भयकाले तु सर्वशत्रुविनाशनम्। रामदुर्गं पठेद् भक्त्या सर्वोपद्रवनाशनम्। सर्वसम्पत्प्रदं नृणां स गच्छेद् वैष्णवं पदम्। ॐ श्रीरामो रक्षेन मां प्राच्यां रक्षेदयां यातु लक्ष्मणः। प्रीतिच्यां भरतो रक्षेत् उदिच्यां शत्रुमर्दनः। ऐशान्यां जानकी रक्षेत् आग्नेयां रविनन्दनः। विभीषणस्तु नैऋत्यां वायव्यां वायुनन्दनः। ऊर्ध्वं रक्षेन् महाविष्णुर्मध्यं पातु नृकेसरी। अधस्तु वामनः पातु सर्वतः पातु केशवः। सर्वदा कपीसेनाद्याः
सर्वमर्कटनायकाः चतुर्द्वारं सदा रक्षेत् चतुर्भिः कपिपुङ्गवैः श्रीरामाख्यं महादुर्गं विश्वामित्रकृतं शुभं यः स्मरेद् भयकाले तु सर्वशत्रुविनाशनं रामदुर्गं पठेद् भक्त्या सर्वोपद्रवनाशनं सर्वसम्पत्प्रदं नृणां स गच्छेद् वैष्णवं पदम्। ॐ श्रीरामो रक्षेन् मां प्राच्यां रक्षेद् यां यातु लक्ष्मणाः प्रीतिच्यां भरतो रक्षेद् उदिच्यां शत्रुमर्दनाः ऐशान्यां जानकी रक्षे आग्नेयां रविनन्दनाः विभीषणस्तु नैऋत्यां वायव्यां वायुनन्दनाः ऊर्ध्वं रक्षेन् महाविष्णुर्मध्यं पातु नृकेसरी अधस्तु वामनः पातु सर्वतः पातु केशवाः सर्वदा कपीसेनाद्याः सर्वमर्कटनायकाः चतुर्द्वारं सदा रक्षेत् चतुर्भिः कपिपुङ्गवैः श्रीरामाख्यं महादुर्गं विश्वामित्रकृतं शुभं यः स्मरेद् भयकाले तु सर्वशत्रुविनाशनं रामदुर्गं पठेद् भक्त्या सर्वोपद्रवनाशनं सर्वसम्पत्प्रदं नृणां स गच्छेद् वैष्णवं पदम्। ॐ श्रीरामो रक्षेन् मां प्राच्यां रक्षेद् यां यातु लक्ष्मणाः प्रीतिच्यां भरतो रक्षेद् उदिच्यां शत्रुमर्दनाः ऐशान्यां जानकी रक्षे आग्नेयां रविनन्दनाः विभीषणस्तु नैऋत्यां वायव्यां वायुनन्दनाः ऊर्ध्वं रक्षेन् महाविष्णुर्मध्यं पातु नृकेसरी अधस्तु वामनः पातु सर्वतः पातु केशवाः सर्वदा कपीसेनाद्याः सर्वमर्कटनायकाः चतुर्द्वारं सदा रक्षेत् चतुर्भिः कपिपुङ्गवैः श्रीरामाख्यं महादुर्गं विश्वामित्रकृतं शुभं यः स्मरेद् भयकाले तु सर्वशत्रुविनाशनं रामदुर्गं पठेद् भक्त्या सर्वोपद्रवनाशनं सर्वसम्पत्प्रदं नृणां स गच्छेद् वैष्णवं पदम्। ॐ श्रीरामो रक्षेन् मां प्राच्यां रक्षेद् यां यातु लक्ष्मणाः प्रीतिच्यां भरतो रक्षेद् उदिच्यां शत्रुमर्दनाः ऐशान्यां जानकी रक्षे आग्नेयां रविनन्दनाः विभीषणस्तु नैऋत्यां वायव्यां वायुनन्दनाः ऊर्ध्वं रक्षेन् महाविष्णुर्मध्यं
मध्ययं पातु निर्केसरी अधस्तु वामनः पातु सर्वतः पातु केशवाः सर्वदा कपीसेनाद्याः सर्वमर्कटनायकाः चतुर्द्वारं सदा रक्षेत् चतुर्भिः कपिपुङ्गवैः श्रीरामाख्यं महादुर्गं विश्वामित्रकृतं शुभं यः स्मरेद् भयकाले तु सर्वशत्रुविनाशनं रामदुर्गं पठेद् भक्त्या सर्वोपद्रवनाशनं सर्वसम्पत्प्रदं नृणां स गच्छेद् वैष्णवं पदम्। ॐ श्रीरामो रक्षेन् मां प्राच्यां रक्षेद् यां यातु लक्ष्मणाः प्रीतिच्यां भरतो रक्षेद् उदिच्यां शत्रुमर्दनाः ऐशान्यां जानकी रक्षे आग्नेयां रविनन्दनाः विभीषणस्तु नैऋत्यां वायव्यां वायुनन्दनाः ऊर्ध्वं रक्षेन् महाविष्णुर्मध्यं पातु निर्केसरी अधस्तु वामनः पातु सर्वतः पातु केशवाः सर्वदा कपीसेनाद्याः सर्वमर्कटनायकाः चतुर्द्वारं सदा रक्षेत् चतुर्भिः कपिपुङ्गवैः श्रीरामाख्यं महादुर्गं विश्वामित्रकृतं शुभं यः स्मरेद् भयकाले तु सर्वशत्रुविनाशनं रामदुर्गं पठेद् भक्त्या सर्वोपद्रवनाशनं सर्वसम्पत्प्रदं नृणां स गच्छेद् वैष्णवं पदम्। ॐ श्रीरामो रक्षेन् मां प्राच्यां रक्षेद् यां यातु लक्ष्मणाः प्रीतिच्यां भरतो रक्षेद् उदिच्यां शत्रुमर्दनाः ऐशान्यां जानकी रक्षे आग्नेयां रविनन्दनाः विभीषणस्तु नैऋत्यां वायव्यां वायुनन्दनाः ऊर्ध्वं रक्षेन् महाविष्णुर्मध्यं पातु निर्केसरी अधस्तु वामनः पातु सर्वतः पातु केशवाः सर्वदा कपीसेनाद्याः सर्वमर्कटनायकाः चतुर्द्वारं सदा रक्षेत् चतुर्भिः कपिपुङ्गवैः श्रीरामाख्यं महादुर्गं विश्वामित्रकृतं शुभं यः स्मरेद् भयकाले तु सर्वशत्रुविनाशनं रामदुर्गं पठेद् भक्त्या सर्वोपद्रवनाशनं सर्वसम्पत्प्रदं नृणां स गच्छेद् वैष्णवं पदम्। ॐ श्रीरामो रक्षेन् मां प्राच्यां रक्षेद् यां यातु लक्ष्मणाः प्रीतिच्यां भरतो रक्षेद् उदिच्यां शत्रुमर्दनाः ऐशान्यां जानकी रक्षे
आग्नेयां रविनन्दनः विभीषणस्तु नैऋत्यां वायव्यां वायुनन्दनः ऊर्ध्वं रक्षेन महाविष्णुर्मध्यं पातु नृकेसरी अधस्तु वामनः पातु सर्वतः पातु केशवः सर्वदा कपीसेनाद्याः सर्वमर्कटनायकाः चतुर्द्वारं सदा रक्षेत् चतुर्भिः कपिपुङ्गवैः श्रीरामाख्यं महादुर्गं विश्वामित्रकृतं शुभं यः स्मरेद् भयकाले तु सर्वशत्रुविनाशनं रामदुर्गं पठेद् भक्त्या सर्वोपद्रवनाशनं सर्वसम्पत्प्रदं नृणां स गच्छेद् वैष्णवं पदम्। ॐ श्रीरामो रक्षेन् मां प्राच्यां रक्षेद् यां यातु लक्ष्मणः प्रीतिच्यां भरतो रक्षेद् उदिच्यां शत्रुमर्दनः ऐशान्यां जानकी रक्षेत् आग्नेयां रविनन्दनः विभीषणस्तु नैऋत्यां वायव्यां वायुनन्दनः ऊर्ध्वं रक्षेन महाविष्णुर्मध्यं पातु नृकेसरी अधस्तु वामनः पातु सर्वतः पातु केशवः सर्वदा कपीसेनाद्याः सर्वमर्कटनायकाः चतुर्द्वारं सदा रक्षेत् चतुर्भिः कपिपुङ्गवैः श्रीरामाख्यं महादुर्गं विश्वामित्रकृतं शुभं यः स्मरेद् भयकाले तु सर्वशत्रुविनाशनं रामदुर्गं पठेद् भक्त्या सर्वोपद्रवनाशनं सर्वसम्पत्प्रदं नृणां स गच्छेद् वैष्णवं पदम्। ॐ श्रीरामो रक्षेन् मां प्राच्यां रक्षेद् यां यातु लक्ष्मणः प्रीतिच्यां भरतो रक्षेद् उदिच्यां शत्रुमर्दनः ऐशान्यां जानकी रक्षेत् आग्नेयां रविनन्दनः विभीषणस्तु नैऋत्यां वायव्यां वायुनन्दनः ऊर्ध्वं रक्षेन महाविष्णुर्मध्यं पातु नृकेसरी अधस्तु वामनः पातु सर्वतः पातु केशवः सर्वदा कपीसेनाद्याः सर्वमर्कटनायकाः चतुर्द्वारं सदा रक्षेत् चतुर्भिः कपिपुङ्गवैः श्रीरामाख्यं महादुर्गं विश्वामित्रकृतं शुभं यः स्मरेद् भयकाले तु सर्वशत्रुविनाशनं रामदुर्गं पठेद् भक्त्या सर्वोपद्रवनाशनं सर्वसम्पत्प्रदं नृणां स गच्छेद् वैष्णवं पदम्। ॐ श्रीरामो रक्षेन् मां प्राच्यां
रक्षेद यां यातु लक्ष्मणः प्रीतिच्यां भरतो रक्षेद उदिच्यां शत्रुमर्दनः ऐशान्यां जानकी रक्षे आग्नेयां रविनन्दनः विभीषणस्तु नैऋत्यां वायव्यां वायुनन्दनः ऊर्ध्वं रक्षेन महाविष्णुर्मध्यं पातु निर्केसरी अधस्तु वामनः पातु सर्वतः पातु केशवः सर्वदा कपीसेनाद्याः सर्वमर्कटनायकाः चतुर्द्वारं सदा रक्षेत् चतुर्भिः कपिपुङ्गवैः श्रीरामाख्यं महादुर्गं विश्वामित्रकृतं शुभम् यः स्मरेद् भयकाले तु सर्वशत्रुविनाशनम् रामदुर्गं पठेद् भक्त्या सर्वोपद्रवनाशनम् सर्वसम्पत्प्रदं नृणां स गच्छेद् वैष्णवं पदम्। ॐ श्रीरामो रक्षेन् मां प्राच्यां रक्षेद् यां यातु लक्ष्मणः प्रीतिच्यां भरतो रक्षेद् उदिच्यां शत्रुमर्दनः ऐशान्यां जानकी रक्षे आग्नेयां रविनन्दनः विभीषणस्तु नैऋत्यां वायव्यां वायुनन्दनः ऊर्ध्वं रक्षेन महाविष्णुर्मध्यं पातु निर्केसरी अधस्तु वामनः पातु सर्वतः पातु केशवः सर्वदा कपीसेनाद्याः सर्वमर्कटनायकाः चतुर्द्वारं सदा रक्षेत् चतुर्भिः कपिपुङ्गवैः श्रीरामाख्यं महादुर्गं विश्वामित्रकृतं शुभम् यः स्मरेद् भयकाले तु सर्वशत्रुविनाशनम् रामदुर्गं पठेद् भक्त्या सर्वोपद्रवनाशनम् सर्वसम्पत्प्रदं नृणां स गच्छेद् वैष्णवं पदम्। ॐ श्रीरामो रक्षेन् मां प्राच्यां रक्षेद् यां यातु लक्ष्मणः प्रीतिच्यां भरतो रक्षेद् उदिच्यां शत्रुमर्दनः ऐशान्यां जानकी रक्षे आग्नेयां रविनन्दनः विभीषणस्तु नैऋत्यां वायव्यां वायुनन्दनः ऊर्ध्वं रक्षेन महाविष्णुर्मध्यं पातु निर्केसरी अधस्तु वामनः पातु सर्वतः पातु केशवः सर्वदा कपीसेनाद्याः सर्वमर्कटनायकाः चतुर्द्वारं सदा रक्षेत् चतुर्भिः कपिपुङ्गवैः श्रीरामाख्यं महादुर्गं विश्वामित्रकृतं शुभम् यः स्मरेद् भयकाले तु सर्वशत्रुविनाशनम् रामदुर्गं पठेद् भक्त्या
सर्वोपद्रवनाशनं सर्वसम्पत्प्रदं नृणां स गच्छेद् वैष्णवं पदम्। ॐ श्रीरामो रक्षेन् मां प्राच्यां रक्षेद् यां यातु लक्ष्मणः प्रीतिच्यां भरतो रक्षेत् उदिच्यां शत्रुमर्दनः ऐशान्यां जानकी रक्षेत् आग्नेयां रविनन्दनः विभीषणस्तु नैऋत्यां वायव्यां वायुनन्दनः ऊर्ध्वं रक्षेन् महाविष्णुर्मध्यं पातु नृकेसरी अधस्तु वामनः पातु सर्वतः पातु केशवः सर्वदा कपीसेनाद्याः सर्वमर्कटनायकाः चतुर्द्वारं सदा रक्षेत् चतुर्भिः कपिपुङ्गवैः श्रीरामाख्यं महादुर्गं विश्वामित्रकृतं शुभम् यः स्मरेद् भयकाले तु सर्वशत्रुविनाशनम् रामदुर्गं पठेद् भक्त्या सर्वोपद्रवनाशनं सर्वसम्पत्प्रदं नृणां स गच्छेद् वैष्णवं पदम्। ॐ श्रीरामो रक्षेन् मां प्राच्यां रक्षेद् यां यातु लक्ष्मणः प्रीतिच्यां भरतो रक्षेत् उदिच्यां शत्रुमर्दनः ऐशान्यां जानकी रक्षेत् आग्नेयां रविनन्दनः विभीषणस्तु नैऋत्यां वायव्यां वायुनन्दनः ऊर्ध्वं रक्षेन् महाविष्णुर्मध्यं पातु नृकेसरी अधस्तु वामनः पातु सर्वतः पातु केशवः सर्वदा कपीसेनाद्याः सर्वमर्कटनायकाः चतुर्द्वारं सदा रक्षेत् चतुर्भिः कपिपुङ्गवैः श्रीरामाख्यं महादुर्गं विश्वामित्रकृतं शुभम् यः स्मरेद् भयकाले तु सर्वशत्रुविनाशनम् रामदुर्गं पठेद् भक्त्या सर्वोपद्रवनाशनं सर्वसम्पत्प्रदं नृणां स गच्छेद् वैष्णवं पदम्। ॐ श्रीरामो रक्षेन् मां प्राच्यां रक्षेद् यां यातु लक्ष्मणः प्रीतिच्यां भरतो रक्षेत् उदिच्यां शत्रुमर्दनः ऐशान्यां जानकी रक्षेत् आग्नेयां रविनन्दनः विभीषणस्तु नैऋत्यां वायव्यां वायुनन्दनः ऊर्ध्वं रक्षेन् महाविष्णुर्मध्यं पातु नृकेसरी अधस्तु वामनः पातु सर्वतः पातु केशवः सर्वदा कपीसेनाद्याः सर्वमर्कटनायकाः चतुर्द्वारं सदा रक्षेत् चतुर्भिः कपिपुङ्गवैः
श्रीरामाख्यं महादुर्गं विश्वामित्रकृतं शुभं यः स्मरेद् भयकाले तु सर्वशत्रुविनाशनं रामदुर्गं पठेद् भक्त्या सर्वोपद्रवनाशनं सर्वसम्पत्प्रदं नृणां स गच्छेद् वैष्णवं पदम्। ॐ श्रीरामो रक्षेन् मां प्राच्यां रक्षेद् यां यातु लक्ष्मणाः प्रीतिच्यां भरतो रक्षेत् उदिच्यां शत्रुमर्दनाः ऐशान्यां जानकी रक्षे आग्नेयां रविनन्दनाः विभीषणस्तु नैऋत्यां वायव्यां वायुनन्दनाः ऊर्ध्वं रक्षेन् महाविष्णुर्मध्यं पातु नृकेसरी अधस्तु वामनः पातु सर्वतः पातु केशवाः सर्वदा कपीसेनाद्याः सर्वमर्कटनायकाः चतुर्द्वारं सदा रक्षेत् चतुर्भिः कपिपुङ्गवैः श्रीरामाख्यं महादुर्गं विश्वामित्रकृतं शुभं यः स्मरेद् भयकाले तु सर्वशत्रुविनाशनं रामदुर्गं पठेद् भक्त्या सर्वोपद्रवनाशनं सर्वसम्पत्प्रदं नृणां स गच्छेद् वैष्णवं पदम्। ॐ श्रीरामो रक्षेन् मां प्राच्यां रक्षेद् यां यातु लक्ष्मणाः प्रीतिच्यां भरतो रक्षेद् उदिच्यां शत्रुमर्दनाः ऐशान्यां जानकी रक्षे आग्नेयां रविनन्दनाः विभीषणस्तु नैऋत्यां वायव्यां वायुनन्दनाः ऊर्ध्वं रक्षेन् महाविष्णुर्मध्यं पातु नृकेसरी अधस्तु वामनः पातु सर्वतः पातु केशवाः सर्वदा कपीसेनाद्याः सर्वमर्कटनायकाः चतुर्द्वारं सदा रक्षेत् चतुर्भिः कपिपुङ्गवैः श्रीरामाख्यं महादुर्गं विश्वामित्रकृतं शुभं यः स्मरेद् भयकाले तु सर्वशत्रुविनाशनं रामदुर्गं पठेद् भक्त्या सर्वोपद्रवनाशनं सर्वसम्पत्प्रदं नृणां स गच्छेद् वैष्णवं पदम्। ॐ श्रीरामो रक्षेन् मां प्राच्यां रक्षेद् यां यातु लक्ष्मणाः प्रीतिच्यां भरतो रक्षेद् उदिच्यां शत्रुमर्दनाः ऐशान्यां जानकी रक्षे आग्नेयां रविनन्दनाः विभीषणस्तु नैऋत्यां वायव्यां वायुनन्दनाः ऊर्ध्वं रक्षेन् महाविष्णुर्मध्यं पातु नृकेसरी अधस्तु वामनः पातु सर्वतः पातु केशवाः
सर्वदा कपीसेनाद्याः सर्वमर्कटनायकाः चतुर्द्वारं सदा रक्षेत् चतुर्भिः कपिपुङ्गवैः श्रीरामाख्यं महादुर्गं विश्वामित्रकृतं शुभं यः स्मरेद् भयकाले तु सर्वशत्रुविनाशनं रामदुर्गं पठेद् भक्त्या सर्वोपद्रवनाशनं सर्वसम्पत्प्रदं नृणां स गच्छेद् वैष्णवं पदम्। ॐ श्रीरामो रक्षेन् मां प्राच्यां रक्षेद् यां यातु लक्ष्मणाः प्रीतिच्यां भरतो रक्षेद् उदिच्यां शत्रुमर्दनाः ऐशान्यां जानकी रक्षेत् आग्नेयां रविनन्दनः विभीषणस्तु नैऋत्यां वायव्यां वायुनन्दनः ऊर्ध्वं रक्षेन् महाविष्णुर्मध्यं पातु नृकेसरी अधस्तु वामनः पातु सर्वतः पातु केशवः सर्वदा कपीसेनाद्याः सर्वमर्कटनायकाः चतुर्द्वारं सदा रक्षेत् चतुर्भिः कपिपुङ्गवैः श्रीरामाख्यं महादुर्गं विश्वामित्रकृतं शुभं यः स्मरेद् भयकाले तु सर्वशत्रुविनाशनं रामदुर्गं पठेद् भक्त्या सर्वोपद्रवनाशनं सर्वसम्पत्प्रदं नृणां स गच्छेद् वैष्णवं पदम्।